रण्डं शिरसा देवं गौरीपुत्रविनायकं भक्तवासं स्मरेन्नितमं मायुः कामिथसिद्धये। प्रथमवक्रतुण्ड चैकदन्त द्वितीयकम् तृतीय कृष्णापिङ्गाक्ष गजवक्त्र चतुर्थकम् लम्बोदर पञ्चम च षष्ठ विकटमेव च सप्तम विघ्नराजम च धूम्रवर्ण तथाष्टमम् नवम भालचन्द्र च दशम तु विनायकम् एकादश गणपति द्वादश तु गजाननम् गजाननम्। द्वादशैतानि नमानि त्रिसन्ध्ययः पठेन्नेरः न च विघ्न भयतस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रां मोक्षार्थी लभते गतिम्। जपेत् गणपतिस्तोत्रं षडभिर्मासे फलं लभेत् संवत्सरेण सिद्धि च लभते नात्र संशयः। अष्टानां ब्रह्मणानां च लिखित्वा यः समर्पयत् तस्य विद्या भवेत् सर्वा गणेश प्रसादतः।